हरिः ॐ। सहस्रशीर्षः पुरुषः सहस्राक्षः स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्बोधयक्षभव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एदावानस्य महिमा पादोज्जाया यक्षपुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्व उदयपुरुषः पादोऽसेयाभवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विरादजायत विराजो अधिपुरुषः स जातो अत्यरिक्षत पश्चाद्भूमिमदो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वदा वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मत्शरद्दविः सप्तास्यासन्वरिदयः त्रिसप्तसमदकृताः देवा यज्ञन्तन्वाना अबध्नन् पुरुषन् पशुं तैयज्ञं बहिर्षि प्रौक्षङ्गे पुरुषं जातमक्रदः तेन देवा अयजन्त साद्या ऋषयशये तस्माद्यज्ञात् सर्वहुतः संवृतं प्रषदाज्यम् पशोजिस्ताजिश्चक्रे वायव्यान् आरण्यान् ग्राम्याक्षये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद् यजस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गावोह जज्ञिरे तस्माद् तस्माज्जाता अजावयः यत्पुरुषं यददुः कदिदा व्यकल्पयन् मुखं किमस्य कौ बाहू कावूरुपादावुच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरो तदस्य यद्वैश्यः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुर्सूर्यो अजायन्त मुखान्दिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोऽद्यो समवर्तत पद्यागुं भूमिर्दिशस्तोत्रात् तदा लोगागुं अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदनि यदास्ते दाता पुरस्ताद्यमुदा जहारा शक्रप्रविद्वान् प्रतितश्चतस्रः
तमेवं विद्वानमृतह्य भवति नायपन्दायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाहं प्रदिमानः सजन्ते यत्र पूर्वे साद्या सन्ति देवाः अभ्यस्सम्भूतपृथवैरसाच विश्वकर्मणः समवर्ततादि तस्यत्वष्टा विततद्रूपमेधि तत्पुरुषस्य विश्वमाया नमोऽग्रेः वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतह्य भवति नायपन्दा विद्यते यनाय प्रजापतिश्चरते गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीना पदमिच्छन्ति वेदसः यो देवेभ्य आदपदी यो देवानां पुरोहितः पूर्वो यो देवेभ्य जायता नमो रुचाय ब्राह्मये रुचं ब्राह्मद् अजयनन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे रीक्षते लक्ष्मी च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यातम् इष्टं महिषाणाम् अमुं महिषाणां सर्वं महिषाणाम्